जय बोलो श्री शांतिनाथ भगवान की जय। 2400 तीर्थंकर भगवान की जय। ओम नमः देव्या, ओम नमः देव्या, ओम नमः देव्या। श्री वीतरागाय नमः। नमो अरिहंताणं, नमो सिद्धाणं, नमो आयरियाणं, नमो उवज्झायाणं, नमो लोयसभ्यसाहूडं। चत्तारि मंगलम अरिहंता मंगलम सिद्धा मंगलम साहू मंगलम केवली पन्नतो धम्बो मंगलम। चत्तारि लोगोत्तम अरिहंता लोगोत्तम सिद्धा लोगोत्तम साहू लोगोत्तम केवली पन्नतो धम्बो लोगोत्तमो। चत्तारि शरणं पौवजामि, अरिहंते शरणं पौवजामि, सिद्धे शरणं पौवजामि, साहू शरणं पौवजामि, केवली पन्नतो धम्बो शरणं पौवजामि। ओम ह्रीं श्री अनादि मूल मंत्रभ्यो नमः। सर्वशांतिं तुष्टिं पुष्टिं च कुरु कुरु स्वाहा। ओम नमो अर्हते भगवते श्रीमदे श्री पार्श्वतीर्थंकराय द्वादश गण परविष्टिताय शुक्ल ध्यान पवित्रताय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक मही व्याप्ताय अनंत संसार चक्र परवंदनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय सिद्धाय बुद्धाय त्रिलोक वशंकराय सत्य ज्ञानाय सत्य ब्रह्मणे उपसर्ग विनाशनाय घाती कर्म विनाशनाय अस्माकं अघाती कर्म विनाशनाय अस्माकं श्रीमती कुमकुम जैन, श्री नवीन जैन, श्री अनमोल जैन, श्री राजेश जी जैन, श्रीमती पारुल जी जैन, मनीता जैन, श्री शोभित जैन, श्री सम्यक जैन, मीसू जैन, श्री मीनल जैन, श्री रियांश जैन, श्री अविका जैन, श्री रूबी जैन, आशमा जैन, सोना जैन सह परिवारस्य दिल्ली निवासी सर्व मंगल भवतु। श्री राजेंद्र प्रसाद जैन अधिष्ठिता त्रिलोक तीर्थ धाम श्री दीपक जैन, शैलेश जैन, नवीन जैन, दिवाकर जैन, यथार्थ जैन एवं मुन्नी जैन नोएडा निवासी सह परिवारस्य सर्व मंगल भवतु। श्री संजय जैन, श्रीमती इंदु जैन, डॉक्टर खुशबू जैन, श्री कुणाल जैन नोएडा निवासी सह परिवारस्य सर्व मंगल भवतु। श्री अनमोल जैन छोटा बाजार दिल्ली निवासी सह परिवारस्य सर्व मंगल भवतु। समस्त शांति धारा देखने वाले सुनने वाले सह परिवारस्य सर्व मंगल भवतु। अववादम छिंद छिंद विंदे विंदे मृत्यु भयम अति कामम रति कामम क्रोधम अग्निवायुभयं सर्वशत्रुविघ्नं सर्व उपसर्गं सर्वविघ्नयं सर्वभयं सर्वराजभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वपरमन्त्रं सर्वशूरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारीं सर्वगजमारीं सर्ववश्यमारीं सर्वधान्यमारीं सर्ववृक्षमारीं सर्वगुल्ममारीं सर्वपत्यमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविश्वमारीं सर्ववेताल शाकिनी डाकिनी भयानी सर्ववेदनीयं सर्वमोहिनीयं सर्वकर्माष्टकम्। ओम सुदर्शन महाराज चक्र विक्रम सत्व तेजोवल शौर्यवीर शांतिम पूरे पूरे सर्व जीवानंदिनम सर्व जनानंदिनम सर्व भव्यानंदिनम सर्व गोकुलानंदिनम सर्व ग्राम नगर खेट करवट मूत्रम दौणमुख शंभानंदिनम सर्व लोकानंदिनम सर्व यजमानंदिनम सर्व दुख हन हन दय दय पच पच कुट कुट शीघ्रम शीघ्रम यस्सुखम त्रिलोकेषु व्याधि वष्णवर्जितम अभ्यम क्षेमारोग्यम स्वस्तिरस्तु विधीयते। तव भक्ति प्रसाद लक्ष्मी पुरराजगृह पदवृष्टोपद्रम दारिद्रो भवोपद्रम स्वचक्र परचक्रो। जलोद्भवोपद्रव प्रचंड पवनानम जलोद्भवोपद्रव शाकिनी डाकिनी भूत पिशाच कृतो भवो उपद्रव दुर्भिक्ष व्यापार वृद्धि रहितोपद्रणाम विनाशनम भवतु। अस्माकं श्रीमान राजेश जी जैन, श्री पारुल जी जैन सह परिवार सर्व मंगल भवतु। श्रीमती कुमकुम जैन, श्री नवीन जैन सह परिवार सर्व मंगल भवतु। श्री मनीता जैन, शोभित जैन, सम्यक जैन, मिशु जैन, मीनल जैन सह परिवार, श्री रियास जैन सह परिवार, अविका जैन, रूबी जैन, आसमा जैन, सोना जैन सह परिवार दिल्ली निवासी सर्व मंगल भवतु। श्री राजेंद्र प्रसाद जैन अधिष्ठिता त्रिलोक तीर्थधाम, श्री दीपक जैन, शैलेश जैन, नवीन जैन, दिवाकर जैन, यथार्थ जैन एवं मुन्नी जैन नोएडा निवासी सह परिवार सर्व मंगल भवतु। श्री सुनील जैन, डॉक्टर श्री निधि जैन, कुमारी शुद्धि जैन, कुमारी सात्विक जैन, अवरल जैन जबलपुर निवासी सह परिवार सर्व मंगल भवतु। श्री अनमोल जैन छोटा बाजार दिल्ली निवासी सह परिवार सर्व मंगल भवतु। समस्त शांति धारा देखने वाले सुनने वाले सह परिवार सर्व मंगल भवतु। श्री शांतिरस्तु, शिवमस्तु, जयोस्तु, नित्यमारोग्यरस्तु, सर्वसां पुष्टिरस्तु, तुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु, कुलगोत्र धन्य धान्यम सदा संतु, सद्धर्म श्रीवल आरोग्य वृद्धिरस्तु। ओम नमो अर्हते भगवते प्रक्षण शेष दोष कल्मषाय दिव्य तेजो मूर्ति नमः। श्री शांतिनाथाय शांतिकराय सर्व विघ्न प्रणाशनाय सर्व रोगाप मृत्यु विनाशनाय सर्व परकृत क्षुद्रोपद्रव विनाशनाय सर्व क्षाम डामर कृत विघ्न विनाशनाय ओम हिराम हिरीम हुरुम हुरुम ब्रह अर्हम असि आउषा नमः। सर्व शांतिम तुष्टिम पुष्टिम च कुरु कुरु स्वाहा। ओम ब्रूम छुम पट क्रीटम क्रीटम घाते घाते परविघ्नाय स्फुट स्फुट सहस्त्र खंडान कुरु कुरु परमुद्रान छिंद छिंद परमंत्रान भिंद भिंद छाम छा हुरुम पट सर्व शांतिम तुष्टिम पुष्टिम च कुरु कुरु स्वाहा। ओम ह्रीं श्रीमंतम भगवंतम कृपाल संतम श्री बृहस्वादि महावीर पर्यंतम चतुर्विंशति तीर्थंकर परम दिव्य आद्यनाथ जम्बू द्वीपे भारत क्षेत्रे आरखंडे उत्तराखंड मसूरी नगरे मासोत्तम मासे शुक्ल पक्षे द्वितीया तिथि मंगलवासरे मुनियार का श्रावक श्रावकाणां सकल कर्म छायार्धम इति शांति धारा करोमियम स्वाहा। ओम ह्रीं श्री शांतिनाथाय जगत शांति कराय सर्वोपद्रव शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्री शांतिनाथाय जगत शांति कराय सर्वोपद्रव शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्री शांतिनाथाय जगत शांति कराय सर्वोपद्रव शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्री अनाहत पराक्रमाय सर्व कर्म विनुर्मुक्ताय सिद्ध चक्राधिपति सिद्ध परमेष्ठे नमः। सर्व शांतिम तुष्टिम पुष्टिम च कुरु कुरु स्वाहा। आस्तां तवस्तवन्मस्त समस्त दोषं त्वदशङ्खितापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणं कुरुते प्रवैव पद्माकरेषु जलजानि विकास भाञ्ज उद्भूत भीषण जलोधर भार भोग्ना शोच्यां दशामुपगताश्च्युत जीविताशा त्वत्पाद पङ्कज रजोमृत दिग्ध देहा मर्त्या भवन्ति मकर ध्वज तुल्य रूपा। ओम नमो भगवती क्षुद्रोपद्रव शांति कारिणी रोग कष्ट जरोपशमम शांतिम कुरु कुरु स्वाहा। ओम ह्रीं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थ भवतु। संपूजिकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानं देशस्य राष्ट्रस्य पुरस्य राज्ञा करोत शान्तिं भगवन् जिनेन्द्र करोत शान्तिं भगवन् जिनेन्द्र करोत शान्तिं भगवन् जिनेन्द्र। जय बोलो श्री शांतिनाथ भगवान की जय। 2400 तीर्थंकर भगवान की जय। उदक चंदन दंदुल पुष्प कै चर सुदीप सुदूप फलार्घ कै धवल मंगल गान रवा कुल जिन ग्रहे जिन शांति महम न्यजे। ओम ह्रीं शांति धारा अक्षय कांति वृषवादि व्रंतभ्यो अनर्घ पद प्राप्त है अर्घम निर्वपामति स्वाहा। शुच जल भले आठो शुच सारता को अर्घ करो तुमको अर्पो भवतार भवदर मोक्ष वरो। 24 श्री जिन चंद आनंद कंद सही पद जजत। ओम ह्रीं श्री वृषवादि विरंतभ्यो चतुर्विंशति तीर्थंकरभ्यो अनर्घ पद प्राप्त अर्घम निर्वपामते स्वाहा। शुच निर्मल नीरम गंध स्वाक्षत पुष्प चरोले मन हर्षा दीप धूप फल अर्घ सुलेख नाचत ताल मृदंग श्री आदिनाथ जी के चरण कमल पर बल बल जाऊं मन वचका। हे करुणा निध भव दुख मेटो याते में पूजो प्रभु। ओम ह्रीं श्री आदिनाथ जिनेन्द्राय अनर्घ पद प्राप्त अर्घम निर्वपामति स्वाहा। हो सजे आठो दरब पुनीत आठो अंग नमो पूजो अष्टम जिन मीत अष्टम अवन गमो। श्री चंद्रनाथ दुत चंद चरणन चंद लगे मन वच तन जजत अमंद आतम। ओम ह्रीं श्री चंद प्रभु जिनेन्द्राय अनर्घ पद प्राप्त अर्घम निर्वपामते स्वाहा। शुचनीर चंदन साल संदन सुमन चरुदी बाधरो अरु धूप फल जुते अर्घ कर कर जोर जुग विनती करो। जग पूज्य परम पुनीत मीत अनंत संत सुहाविनो शिव कंदवंत महंत ध्यावो भ्रंत तंतन साविन। ओम ह्रीं श्री अनंतनाथ जिनेन्द्राय अनर्घ पद प्राप्त अर्घम निर्वपामते स्वाहा। वसुद्रव्य सवारी तुम डिग धारी आनंदकारी द्रग प्यारी तुम हो भवतारी करुणाधारी याते धारी सर नारी। सिर शांत जनेशम नुत चक्रेशम वृश्चक्रेशम चक्रेशम हनि हनि चक्रेशम गुणदेशम दयामृतेशम। ओम ह्रीं श्री शांतिनाथ जिनेन्द्राय अनर्घ पद प्राप्त अर्घम निरूपामति स्वाहा। संघर्षों में उपसर्गों में तुमने समता का भाव धरा आदर्श आपका अमृत वन भक्तों के जीवन में बिखरा। मैं अष्ट द्रव्य से पूजन का शुभ थाल सजा कर लाया हूँ जो पदवी आपने पाई है मैं भी उस पर ललचा। ओम ह्रीं श्री चिंतामणि पारसनाथ जिनेन्द्राय अर्घम निर्वपामति स्वाहा। जल फल वसु सज हिम धार तन मन मोद धरो गुण गाऊं भव दद तार पूजत पाप हर। श्री वीर महा अतवीर सन्मति नायक हो जय वर्धमान गुण धीर सन्मति। ओम ह्रीं श्री महावीर जिनेन्द्राय अनर्घ पद प्राप्त अर्घम निर्वपामति स्वाहा। हो शुद्ध निराकुल से दोषम भवलोक हमारा वासाना रिपुरा गरुदेश लगे पीछे याते शिव पद को पा जाना। निज के गुण निज में पाने को प्रभु वर्ग सजो कर लाया हूँ हे बाहुबली तुम चरणों में सुख सन्मत पाने आ। ओम ह्रीं श्री गोमटेश्वर बाहुबली जिनेन्द्राय अर्घम निर्वपामति स्वाहा। जल फल वसु वृंदा अर्घ अमंदा जजते अनंदा के कंदा मेटो भव पंदा सब दुख द्वंदा हेरा चंदा तुम वन। त्रिभुवन के स्वामी त्रिभुवन नामी अंतर्यामी अविरामी शिवपुर विश्रामी निज निज पामी सिद्ध जजामी सिर। ओम ह्रीं श्री अनाहत पराक्रम सर्व कर्म विनुर्मुक्ता सिद्ध चक्राधिपति सिद्ध परमेष्ठे नमः अनर्घ पद प्राप्त अर्घम निर्वपामति स्व। जल बल आठो दरव चढ़ाए ध्यान व्रत करो मन लाए परम गुरु हो जय जय नाथ परम गुरु हो। दर्श विशुद्ध भावना भाई सोलह ते तंकर पद पाए परम गुरु हो जय जय परम गुरु। ओम ह्रीं श्री दर्शन विशुद्ध्यादि षोडश कारणभ्यो अनर्घ पद प्राप्त अर्घम निरूपांति स्वाहा। 8 दरब मैं अर्घ बनाए, ध्यान पूजो श्री जिन राय, महासुख होय देखे नाथ परम सुख होय। पांचों मेरु असी जिन धाम, सब प्रतिमा जी को करो प्रणाम, महासुख होय देखे नाथ परम सुख। ओम ह्रीं श्री पंचमेरु संबंधी 80 जिन चैत्यालय स्थित जिन प्रतिमाभ्यो अर्घम निर्वपांति स्वाहा। यह अर्घ कियो निज हेत तुमको अर्पत हो, ध्यानत की जो शिव के भूमि समर्पत हो। नंदीश्वर श्री जिन धाम, 52 पुंज करो, वसुदिन प्रतिमा अविराम, आनंद भाव धरो। नंदीश्वर दीप महान, चारों दिश सोए, 52 जिन मंदिर जान, सुर नर। ओम ह्रीं श्री नंदीश्वर दीपे पूर्व पश्चिम उत्तर दक्षिण 52 जिनालय स्थित जिन प्रतिमाभ्यो अर्घम निर्वपांति स्वाहा। जल चंदन अक्षत फूल चरु अरु दीप धूप अत फल लावे, पूजा कोठानंद जो तुम जानत, सो नर ध्यानत सुख पा। तीर्थंकर की ध्वनि गणधर ने सुनि, अंग रचे सुनि ज्ञानमय, सो जिन वरवानी शिव सुख दानी त्रौवन। ओम ह्रीं श्री जन्म को सरस्वती देव फौजलादि अर्घम निरूपांति स्वाहा। जल गंधे अक्षत पुष्प चरुवर दीप धूपायन धरो, ध्यानत करो निर्वय जगत सो जोड़ कर विनती। सम्मेद गढ़ गिरनार चंपा पावपुर कैलाश को, पूजो सदा 24 जिन निर्माण भूमि। ओम ह्रीं श्री चतुर्विंशति तीर्थंकर निर्माण क्षेत्रभ्यो अर्घम निरूपांति स्वाहा। हो तुम शांति शोधा करे हो, तुम ज्ञान देवा करे हो, तुम शांति शोधा करे हो, तुम ज्ञान देवा करे हो। मम हंस चुने मोती, तुम मान सरोवर हो। दो बूंद सुधारस की हमको भी पिला देना, अब तक तो निभाया है आगे भी निभा देना। भगवान मेरी नैया उस पार लगा देना, अब तक तो निभाया है आगे भी निभा देना। भगवान मेरी नैया उस पार लगा दे। आचार्य श्री जी के चरणों में हम झुका रहे अपना माता, जिनके जीवन की हर चर्या बन पड़ी स्वयं की नवगाथा। जैनागम का वह सुधा कलश जो विखराते हैं गली गली, जिनके दर्शन को पा करके खिलती मुरझाए हृदय कली। भावों की निर्मल सरता में अवगाहन करने आया हूँ, मेरा सारा दुख दर्द हरो यह अर्घ भेंटने आया हूँ। हे तपो मूर्त हे आराधक हे योगीश्वर हे महासन, हे अरुण कामना देख सके युग युग तक आगामी वशम। ओम ह्रीं श्री प्रातः स्मरणीय संदेश श्रोमणी आचार्य गुरुवर 108 श्री विद्यासागर मुनिंद्राय, आचार्य श्री समय सागर मुनिंद्राय, मुनि पुंगव श्री सुधा सागर मुनिंद्राय, मुनि श्री प्रमाण सागर मुनिंद्राय, जहाँ जहाँ आचार्य भगवान उपाध्याय भगवान साधु भगवान विराजमान हो, उनके चरणों में 3 9 करोड़ महामुनि राज्यभ्यो अर्घम निर्वपांति स्वाहा। जय बोलो श्री 2400 तीर्थंकर भगवान की जय। महार्घ भी चढ़ा लें। मैं देव श्री अरिहंत पूजो, सिद्ध पूजो चाविशो, आचार्य श्री उपजाय पूजो, साधु पूजो भाविशो, अरिहंत वासित वैन पूजो, द्वादशांग रचो गनि पूजो, दिगंबर गुरु चरण शिव हेत सब आशा, सर्वज्ञ वासित धर्म दश।